हरि ॐ आनो भद्राः क्रतवो जन्तु विषवतो दबधासो अपरीतास उद्भिदः देवानो यथा सदमिद्वृधे असन्नपरायुव रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्जोयतां देवानां रातिरभिनो निवर्तताम् देवानां सख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भगमितरमदितेन्दक्षमश्रीधाम अर्जमडं वरुणगं सोममस्विना सरस्वतीना सुभगामयस्करत् तन्नवादो मयो भुवातुभ्येखजं तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदस्विना श्रीणुतं विष्णुया जुवाम तमीशानं जगतस्तस्थुखसपतिं धियञ्जिन्नवमावासे हुमहे वयं पुखानो यथा वेदसाम सद्वृधे रक्षिता पायुरदवधाः स्वस्तये स्वस्ति न इन्द्रो वृद्धसरवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु प्रेखदसवा मारुतः पृश्निमातरः सुभञ्जवनो विदथे कुजगमायाः अग्निर्जिह्वा मानवः सूरचक्षसो विश्वेनो देवा अवसागमान्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्च जतराः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनु बिर्व्यासेमहि देवहितं जदायुः शतमिन्नु शारदो अन्ति देवा जतरानश्चकरा जरसं तनूनां। पुतरासो जतरा पितरो भवन्ति मानो मध्यारे रेखतायुर्गन्तो आदित्यर्द्यौरादितिरन्तरिक्षमादिते माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनितवाम् द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभयो भयान्नः पशुभ्यः सुशान्तिर्भवतु सर्वारिष्ट सुशान्तिर्भवतु।